नमः संस्कृताय। नमः संस्कृताय। संस्कृत गंगा द्वारा आयोजिते अस्मिन् संस्कृत भाषा शिक्षण वर्गे भवतां भवतीनां हार्दम् अभिनन्दनं स्वागतम्। आगच्छन्तु वयं सर्वेरपि मिलित्वा संस्कृत सम्भाषणं कुर्मः। प्रारम्भ। नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृतवाणी, सदने सदने जन जन वदने जयतु चिरं कल्याणी। सत्यशील सौंदर्य समीरा ज्ञान जलागति सारा, छल छल कल कल प्रवहतु दिशि दिशि पावन संस्कृत धारा। छल छल कल कल प्रवहतु दिशि पावन संस्कृत धारा, पावन संस्कृत धारा, पावन संस्कृत धारा। इदानीं वयं षष्ठी विभक्तेः अभ्यासं कुर्मः। वयं पूर्वमपि षष्ठी विभक्तेः अभ्यासं कृतवन्तः, यथा रामः रामस्य, रामः बालकः दीपकः दीपेन्द्रः अम्बिकेशः महादेवः योगेशः आर्येन्द्रः सुशीलः सुनीलः गौतमः दीपिका दीपिकायाः राधिका हेमा लता सीता गीता लेखनी अंकनी पुनः पूर्णी पुनः पूरण्या पुनः पूर्णी उत्तर रामचरितम महावीर चरितम अभिज्ञान शाकुंतलम यमुना नगरम यमुना नगरम उत्तर प्रदेशः लेखनी भगिनी सुधा। अत्र दृष्ट्वा एकमेकं वाक्यं वदन्ति। वदन्तु एकमेकं वाक्यं। सीता रामः पत्नी। सीता रामस्य पत्नी। सीता रामस्य पत्नी। अग्रे भरत अग्रजः। रामः भरतस्य अग्रजः। गणेशः शिवस्य पुत्रः। गणेशः शिवस्य पुत्रः। जवाहरलालः इन्द्रायाः जनकः। जवाहरलालः इंदिरायाः जनकः। कृष्णः रुक्मण्याः पति। कृष्णः रुक्मण्याः पतिः। शोभनम्। कंसः देवक्याः सहोदरः। कंसः देवक्यः सहोदरः। नगरस्य मुख्यः। उत्तमम्। अग्रे शिवः पार्वत्याः पति। शिवः पार्वत्याः पतिः। रामः भरतस्य अग्रजः। रामः भरतस्य अग्रजः। लक्ष्मणः सुमित्रस्य। एतत् वृक्षस्य फलम्। उत्तमम्। एतत् गृहस्य द्वारम्। एतत् गृहस्य द्वारम्। शिवः पार्वत्याः पति। शिवः पार्वत्याः पतिः। विश्वामित्रः शिष्यस्य श्रीरामचन्द्रः। विश्वामित्रस्य शिष्यः श्रीरामचन्द्रः। लक्ष्मणः सुमित्रायाः पुत्रः। लक्ष्मणः सुमित्रायाः पुत्रः। उत्तमम्। महादेवः जितेन्द्रस्य पुत्रः। महादेवः जितेन्द्रस्य पुत्रः। उत्तमम्। देवक्याः सहोदरः। कंसः देवक्याः सहोदरः। उत्तमम्। अम्बिकेशः संस्कृत गंगायाः पुत्रः। अम्बिकेशः संस्कृत गंगायाः पुत्रः। बहुशोभनम्। रामः भरतस्य अग्रजः। रामः भरतस्य अग्रजः। गणेशः शिवपुत्रः। गणेशः शिवस्य पुत्रः। जवाहरलाल इन्द्रायाः पुत्रः। उत्तमम्। समीचीनम्। बहुवचनतः पूर्वं वयम् एकं पुनः नपुंसकलिङ्गस्यापि अभ्यासं कुर्मः, यथा तत् तत् किम् तत् किम्। इदानीं पश्यन्तु, इदानीं चिन्तयन्तु दूरदर्शनं किमस्ति? दूरदर्शनं। तत् दूरदर्शनं किमस्ति? तत् किं दूरदर्शनं? तत् दूरदर्शनं। पुनः अस्ति एतत्।
एतत् मुखम किम मुखम एतत् शरीरम किम शरीरम यूतकम एतत् यूतकम वस्त्रम एतत् वस्त्रम बालकः सः बालकः कः बालकः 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 बालकाः ते बालकाः ते बालकाः के बालकाः के बालकाः छात्राः के छात्राः के छात्रः कः छात्रः सः छात्रः कः छात्रः के छात्राः ते छात्राः के बालकाः के बालकाः के सेवकाः के सेवकाः के स्वयं सेवकाः के उत्तमाः ते उत्तमाः के उत्तमाः चिन्तयन्तु शिक्षकः सः शिक्षकः कः शिक्षकः ते शिक्षकाः के शिक्षकाः सः छात्रः ते छात्राः के छात्राः के बालकाः ते बालकाः के बालकाः अत्र अस्ति वदन्तु चषकः चमसाः सुधाखण्डः दण्डः अहम् एकवचनं वदामि भवन्तः बहुवचनं वदन्तु यथा चषकः चषकाः चमसः सुधाखण्डः दण्डः विद्युत्कोशः तालः दर्पणः स्यूतः दीपः घटः आसन्दः गोलदीपः पिञ्जः शिलाखण्डः करदीपः छात्रा का छात्रा सा छात्रा सा छात्रा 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 छात्राः ताः छात्राः काः छात्राः काः बालिकाः ताः बालिकाः काः बालिकाः काः महिलाः काः नायिकाः काः लेखिकाः ताः लेखिकाः काः सेविकाः का छात्रा का छात्रा माला का माला का माला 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 मालाः ताः मालाः काः मालाः इदानीम् अहम् एकवचनं वदामि भवन्तः बहुवचनं वदन्तु माला मालाः माला अग्निपेटिका अग्निशलाका वर्तिका कुंचिका मापिका स्थालिका पेटिका पत्रिका संचिका प्रवेशिका छुरिका पादरक्षा इष्टिका नासिका घटी का घटी का घटी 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 घट्यः ताः घट्यः काः घट्यः काः घट्यः का घटी जंगम दूरवाणी का जंगम दूरवाणी का जंगम दूरवाणी काः जंगम दूरवाण्यः काः जंगम दूरवाण्यः ताः जंगम दूरवाण्यः लेखनी लेखन्यः लेखनी अंकनी मार्जनी वर्णलेखनी घटी सूची कूपी योजनी
सम्मार्जनी भगिनी जननी अंगुली द्रोणी देवी दूरवाणी योजनी जानति किं भवति योजनी भवति स्टेपलर योजनी भवति स्टेपलर वर्णलेखनी जानन्ति स्केच पेन भवति वर्णलेखनी अंकनी अंकनी पेंसिल भवति स्पष्टं किमस्ति फलं तत् फलं किं फलं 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 फलानि तानि फलानि कानि फलानि किं फलं तत् फलं किं फलं कानि फलानि किम आम्रम तत् आम्रम किम आम्रम कानि आम्राणि कानि आम्राणि तानि लोकयानम किम लोकयानम किम लोकयानम तानि लोकयानानि कानि लोकयानानि कानि लोकयानानि तानि लोकयानानि चित्रम चित्रम फलम पत्रम विमानम तिलकम पुष्पम कंदुकम पुस्तकम उपनेत्रम फेनकम लोकयानम लोकयानानि करवस्त्रम करवस्त्रम व्यजनम द्वारम मुखम मुखम बालकः बालकाः बालकः महिला महिला नदी फलं फलं पर्णं पर्णानि अहम् एकवचनं वदामि भवन्तः बहुवचनं वदन्तु लोकयानं लोकयानानि विमानं मार्जनी मार्जन्यः मार्जनी मार्जन्यः दर्वी दर्व्यः दर्वी ध्वनिमुद्रिका ध्वनिमुद्रिकाः माला चषकः चिटिका इष्टिका दर्पणः मापपट्टः तालः औषधम् औषधानि औषधं गंधवर्तिका योजनी योजनी योजन्यः योजनी छात्रः छात्राः छात्रः नदी नेत्रं बालिका नगरी यंत्रं विश्वविद्यालयः फलानि फलं यत्र बहुवचनम् अस्ति तत्र एकवचनं यत्र एकवचनम् अस्ति तत्र बहुवचनं फलानि फलं फलकं फलकानि कर्णाः कर्णः नासिका नासिकाः हस्ताः हस्तः मार्गः पुस्तकानि पुस्तकं कान्ता पत्न्यः पत्नी पत्न्यः गजाः गजः मापिका कुञ्चिकाः कुञ्चिका आसन्दः सूच्यः सूची सूच्यः दर्पणाः दर्पणः पादः छत्राणि छत्रं छत्रं जानन्ति छाता भवति पिञ्जाः पिञ्जः पिञ्जः जानाति न जानन्ति पिञ्जः स्विच भवति स्विच भवति पिञ्जः दण्डाः दण्डः दण्डाः अङ्गुल्यः अङ्गुली अङ्गुल्यः
सेवकः सेवकाः द्वाराणि द्वारं भाषाः भाषा